ઓમ નમઃ શિવાય, જય મા દુર્ગે। આજ છઠ્ઠી નવરાત્રિ, છઠ્ઠું નોરતું મા કાત્યાયની, કાત્યાયની ભગવતીનું છઠ્ઠું સ્વરૂપ ये महर्षि कात्यायनी, कात्यायन की पुत्री अमोघ फलदायिनी माँ कात्यायनी होती है और सभी साधक बहुत दिव्यता से माँ कात्यायनी का पूरा अपने आज्ञा चक्र में ध्यान करेंगे और ध्यान से पहले माँ दुर्गा सप्तशती के बीज मंत्र की साधना करेंगे। तो शुरू करते हैं। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। वक्रतुंडाय हुं, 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 वक्रतुंडाय हुं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। ओम रुं जुं स सिद्गुरुवे नमः। ओम रुं जुं स सिद्गुरुवे नमः। ओम रुं जुं स सिद्गुरुवे नमः। ओम रोम आदिनाथाय नमः। ओम रोम कस्पाय नमः। ओम रोम अत्रय नमः। ओम रोम वसिष्ठाय नमः। ओम रोम विश्वामित्राय नमः। ओम रोम गौतमाय नमः। ओम रोम जमदग्न्यै नमः। ओम रोम भारद्वाजाय नमः। ओम रोम वाल्मीक्यै नमः। ओम रोम दधीच्यै नमः। ओम ह्रीं लोपामुद्राय नमः। ओम ह्रीं अगस्त्याय नमः। ओम द्रां दत्तात्रेय नमः। ओम रोम मार्कंडेय नमः। ओम रोम मत्स्येन्द्रनाथाय नमः। ओम रोम गौरक्षनाथाय नमः। ओम रोम नवनाथाय नमः। ओम रोम बसवेश्वराय नमः। ओम रोम नित्यानंदाय नमः। ओम रोम जगन्नाथाय नमः। ओम रोम शिवानंदाय नमः। अवधूतं महासिद्धं आदिव्याधि प्रशमनं भोगमोक्षं परं देवं महासिद्धं नमाम्यहम्। ओम परमेश्वर परमेश्वर्यै नमः। ओम रोम भवाय देवाय नमः। ओम रोम सर्वाय देवाय नमः। ओम रोम रुद्राय देवाय नमः। ओम रोम भीमाय देवाय नमः। ओम रोम उग्राय देवाय नमः। ओम रोम महतो देवाय नमः। ओम रोम पशुपते देवाय नमः। ओम रोम ईशानाय देवाय नमः। ओम रोम असितांग भैरवाय नमः। ओम रोम रुरु भैरवाय नमः। ओम रोम चंड भैरवाय नमः। ओम रोम क्रोध भैरवाय नमः। ओम रोम उन्मत्त भैरवाय नमः। ओम रोम कपाल भैरवाय नमः। ओम रोम भीषण भैरवाय नमः। ओम रोम संहार भैरवाय नमः। सिद्ध कुंजिका स्तोत्र। ओम ऐं ह्रीं क्लीं चामुंडाय विच्चे। ओम ग्लों हुं क्लीं झुं स ज्वालाय ज्वालाय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुंडाय विच्चे ज्वल हं सं लं सं फट् स्वाहा। नमस्ते रुद्ररूपणीये नमस्ते मधुमर्दनी नमः कैटभारणीये नमस्ते महिषार्दुनी नमस्ते शुभंत्रेंच निशुंभासुरधात्नी जागृति महादेवी जपम सिद्धं कुरु मे। ऐंकारी सृष्टि रूपाय ऐंकारी प्रतिपालिका क्लेंकारी कामरूपणीये बीज रूपे नमस्तुते। चामुंडा चंद्रघातींच ऐंकारी वरदायिनी विच्चे चा भयदा नित्यं नमस्ते मंत्ररूपणी। धाम धीम धूम ध्रुजटे पत्नी वाम वीम वुम वागेश्वरी क्राम क्रीम क्रूम कालिका देवी साम सीम सुम मे शुभम करु। ओम होम होम हुंकार रूपणीये जम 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 जन्मनांदनी भ्राम भ्रीम भ्रूम भैरवी भद्रे भवन न्यायते नमो नमः। अम कम तम चम तम तम पम यम सम वीम धूम एम वीम हम सम तिजाग्रम तिजाग्रम त्रोटय त्रोटय दीप्तम कुरु कुरु स्वाहा। पाम पेम पूम पार्वती पूर्णा खाम खेम कुम खेचरी तथा साम सीम सुम सप्तसती देव्या मंत्र सिद्धस्य कुरु स्मे। ओम नमः चंडिकाय। ओम श्री दुर्गा अर्पणम नमस्तु। माँ दुर्गा देवी कवच। ओम दुर्गे दुर्गे रक्षणी ठठ स्वाहा। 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 मृत संजीवनी मंत्र। ओम रूम जुम स ओम भूर्भुवः स्व ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुक्मि बंधना मृत्युर्मोक्षीयमामृताम्। ओम स्वः भुव भू ओम सह जुम्रुम ओम। ओम अस्य श्री प्रथम चरित्रस्य ब्रह्मा ऋषि माँ काली देवता गायत्री छंद नंदा शक्ति रक्त दंतिका बीजम अग्निस्तत्वम ऋग्वेद स्वरूपम श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोग। ओम बीजंत्राय विद्महे तत्प्रधानाय धीमहि तन्नो शक्ति प्रचोदयात्। श्रीं ह्रीं क्लीं श्रीं प्रीं रां ह्रीं सौं प्रेम ह्रैं लहीं लीं स्त्रीं क्रां सलीं क्रीं चां भैं क्रीं वैं रों युं जुं हं सं सं रों यं वीं वैं चैं ह्रीं क्रं सं कं श्रीं त्रों स्त्रां जैं रों द्रां द्रों रां दुं सां ह्रीं स्रों जुं लहुं श्रूं प्रीं रं वं ब्रीं ब्लूं स्त्रों ब्लां लुं शं रां रों सौं क्रूं सौं सौं वं त्रुं क्लों क्लूं क्लीं श्रीं ब्लूं ठां ठ्रीं स्त्रां स्लूं कें चां फ्रां झीं लूं स्लूं नौं स्त्रों प्रूं स्त्रूं ब्रीं आं जों वों ओं श्रों रूं रूं क्लीं दुं ह्रीं गुं लां रां गं ऐं श्रों जुं डैं श्रों छ्रां क्लीं ओम नमः चंडिकाय। ओम श्री दुर्गा अर्पणं नमस्तु। ओम अस्य श्री मध्यम चरित्रस्य विष्णु ऋषि महालक्ष्मी देवता उष्णिक छंद शाकंभरी शक्ति दुर्गा बीजम वायुस्तत्वं यजुर्वेद स्वरूपं श्री महालक्ष्मी प्रीत्यर्थे मध्यम चरित्र जपे विनियोग। ओम बीजंत्राय विद्महे तत्प्रधानाय धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रों श्रीं सुं रों ह्रीं अं क्लीं चामुण्डां यें वीं चैं ऐं सौं ब्रां त्रों लुं वं रां क्रीं सौं यं ऐं मुं स अं सं सौं सं हं रों म्लीं युं त्रुं स्त्रीं आं प्रें सं रां स्मुं ॐ गुं व्युं रुं वैं रां क्रूं मुं लहीं श्रां दुं दुदुं सौं क्रां सहुं लुं श्रीं गैं क्रूं त्रीं स्फीं कसीं फ्रों ह्रीं ह्रीं श्रीं सां स्मीं रों डुं। ओम नमः चंडिकाय। ओम श्री दुर्गा अर्पणं नमस्तु। ओम अस्यै श्री दुर्गा अर्पणं नमस्तु। श्रों क्लीं सां स्त्रों प्लूं ग्लौं क्रों व्रीं श्रीं ह्रीं रों श्रां ग्रीं क्रूं क्रीं यां लुं दुं क्षं ह्रीं क्रों स्म्लीं वां श्रूं ग्लूं लीं प्रें रूं रां दैं नुं आं फ्रां जुं फ्रां प्रीं दं फ्रीं ह्रीं सुं श्रों ऐं जुं हं सं। ओम नमः चंडिकाय। ओम श्री दुर्गा अर्पणं नमस्तु। श्रों सौं दिं प्रें यां रुं भं सुं श्रां ॐ लुं डुं जुं धुं त्रें लहिं श्रीं लहिं श्रीं ऐं रां लहुं क्लूं क्रां लुं फ्रें क्रीं लुं दैं श्रां श्रों रों वीं ह्रीं त्रों रों गिं युं लहिं लहुं श्रों ॐ अं महों प्रीं। ओम नमः चंडिकाय। ओम श्री दुर्गा अर्पणं नमस्तु। ओम अस्य श्री उत्तर चरित्रस्य रुद्र ऋषि मा सरस्वती देवता अनुष्टुप छंद भीमा शक्ति भामरी बीजं सूर्यस्तत्वं सामवेद स्वरूपं श्री महासरस्वती प्रीत्यर्थे उत्तर चरित्र जपे विनियोग। ओम बीजंत्राय विद्महे तत्प्रधानाय धीमहि तन्नो शक्ति प्रचोदयात्। श्रों प्रीं ॐ ह्रीं लीं त्रों क्रीं रों ह्रीं श्रीं रूं क्लीं रों स्त्रीं लीं प्लूं असौं स्त्रीं ग्लूं व्रीं स्रौं। लुं लुं द्रां कसां स्मीं ग्लौं स्कं द्रौं सक्लौं क्रौं चश्रीं लुं क्लौं सां लहिं श्रूं लिं लिं सं लुं सुं श्रूं ઝું સ્લીં સ્કીં ક્લાં શ્રૂં રં રીં કસૃં દ્રૌં ક્લું ગાં સં લસ્રાં ફ્રીં સ્લાં લું લું ફ્રેં ઓમ શ્લીં રામ ઓમ લહું રૂં નમ સ્ત્રાં વમ મમ મક્લીં સાં લમ વેં લું રોમ એમ ચેમ ક્લીં લહિં સ્લીં પ્રૂં શ્રોમ રોમ એમ ભ્રૂમ કસ્ત્રીં આમ ક્રૂમ ત્રુમ ડુમ જામ લહુમ ફ્રોમ ક્રોમ ક્રીમ ગ્લુમ છક્લીમ રમ કસેમ સહુમ શ્રોમ શ્રીમ ઓમ ક્લુમ લહુમ લુમ સ્કીમ સ્ત્રોમ સ્મુમ સમક્લીમ વેમ સેમ ભૂમ લામ શ્રોમ રોમ એમ સહેમ રીમ શ્રીમ પ્રેમ રૂમ ચછુમ લહુમ કમ દ્રેમ શ્રોમ આ સામ રોમ એમ સ્કીમ. ઓમ નમઃ ચંડિકાય. ઓમ શ્રી દુર્ગાર્પણમ નમસ્તુ. શ્રોમ ઓમ ત્રુમ રોમ ક્રોમ શ્રોમ ત્રીમ ક્લીમ પ્લુમ રીમ રોમ શ્રોમ અરેમ અરોમ શ્રીમ ક્રામ રૂમ છામ સમક્લીમ લુમ સોમ રોમ ક્રોમ સોમ. ઓમ નમઃ ચંડિકાય. ઓમ શ્રી દુર્ગાર્પણમ નમસ્તુ. શ્રોમ ક્રોમ લહિમ રમ મુમ ત્રોમ રોમ ઓમ હસુમ ક્લુમ ક્રેમ નેમ લુમ સ્લીમ પ્લુમ સામ સ્લુમ પ્લીમ પ્રેમ અમ ઓમ લીમ શ્રામ સહોમ શ્રોમ પ્રેમ સ્વીમ. ઓમ નમઃ ચંડિકાય. ઓમ શ્રી દુર્ગાર્પણમ નમસ્તુ. શ્રોમ લીમ પ્રુમ એમ રોમ ક્રોમ રોમ એમ એમ સ્લીમ ફ્રોમ લુમ શ્રોમ રોમ ફ્રોમ ગ્લોમ સ્મોમ શ્રોમ સહોમ શ્રીમ અસેમ સ્લીમ લસીમ રોમ વેમ બ્લુમ બ્લીમ સ્ત્રોમ બ્રૂમ સક્લીમ શ્રોમ રીમ રીમ સીમ સમક્લીમ વેમ સીમ ક્લોમ રોમ ક્લુમ તિમ લુમ રમ સ્લુમ ઓમ લહોમ સ્લીમ યામ થલીમ લહીમ ગ્લોમ રોમ પ્રામ ક્રીમ ક્લીમ નસ્લુમ રીમ રોમ રેમ બ્રમ શ્રોમ સોમ શ્રીમ પશુમ સ્ત્રોમ દ્રોમ સ્ત્રામ હસ્લીમ સસ્લીમ. ઓમ નમઃ ચંડિકાય. ઓમ શ્રી દુર્ગા અર્પણમ નમસ્તુ. રોમ ક્લીમ લોમ શ્રોમ ગ્લીમ રોમ સોમ એમ બ્રોમ સ્ત્રામ બ્લુમ આમ શ્રીમ ક્રોમ શ્રોમ પ્રેમ ક્લીમ રોમ રોમ ક્રીમ લીમ ગ્લોમ સુમ પ્લીમ રોમ સ્ત્રામ સહોમ સ્લુમ કસ્લીમ સ્ત્રીમ સ્તુમ ચેમ વેમ સ્લુમ રૂમ સ્લુમ સ્લુમ ક્રોમ ક્રામ સસ્લીમ સ્લુમ બ્રુમ રોમ ક્રામ ફ્રોમ. ઓમ નમઃ ચંડિકાય. ઓમ શ્રી દુર્ગાર્પણમ નમસ્તુ. શ્રોમ રેમ બ્લુમ રેમ લુમ રમ શ્રીમ રેમ ગ્લીમ શ્રોમ ધુમ દ્રુમ દ્રોમ શ્રીમ સ્લુમ બ્રોમ ફ્રેમ રામ ઝુમ સો સ્લોમ પ્રેમ સ્વામ પ્રેમ ફ્રામ ક્રીમ શ્રીમ રામ સ ક્લીમ વેમ એમ જસ્લીમ. ઓમ નમઃ ચંડિકાય. ઓમ શ્રી દુર્ગાર્પણમ નમસ્તુ. શ્રોમ ક્રૂમ શ્રીમ લીમ પ્રેમ સો સહોમ શ્રોમ ક્લીમ પ્રેમ સક્લીમ પ્રેમ ગ્લોમ સુમ હસીમ સ્તોમ લીમ લીમ સ્તુમ જસીમ ફ્રૂમ ક્રૂમ ક્રોમ લુમ સ્મીમ શ્રૂમ એમ ઝુમ ત્રેમ દુમ રોમ ક્લીમ શ્રોમ રોમ સ્વમ બ્રોમ સ્વુમ રહિમ લમ સોમ સેમ લહિમ રીમ વિમ બ્લીમ સમક્લીમ સ્ત્રામ પ્રમ લીમ સ્ત્રુમ સ્મામ સ્તુમ સહિમ થપ્રીમ ક્રોમ શ્રામ લીમ. ઓમ નમઃ ચંડિકાય. ओम श्री दुर्गार्पणं नमस्तु। ह्रीं ओं श्लीं ऐं क्लीं क्रों श्रूं प्रां स्कीं द्रूं फ्रें रं सुं रं सं चैं रूं प्लीं ब्रूं आं ओं ह्रीं क्रीं द्रां ससीं श्रीं श्लीं क्लीं श्लूं ह्रीं क्लीं ओं त्रों श्रों ऐं प्रें धूं क्लूं ओं श्रों चैं रूं क्लीं क्षां ओं नमः चंडिकाय। ओम श्री दुर्गार्पणं नमस्तु। श्रों ब्रीं ओं ओं रां श्रीं श्रां ओं क्लीं सौं ह्रीं क्रीं लूं ह्रीं क्लीं प्लीं श्रीं लीं श्रूं रां रूं ह्रीं स्त्रों ओं सुं प्रीं श्रां श्रीं ओं आं ओं ह्रीं ओं नमः चंडिकाय। ओम श्री दुर्गार्पणं नमस्तु। ओम रूं जूं स ओं भूर्भुवः स्वं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुक्मी बंधना मृत्युर्मोक्षीयमामृतां दुर्गा दुर्गति शमनी दुर्गा पद्मनिवारणी दुर्गम छेदनी दुर्गसाधनी दुर्गनाशनी दुर्गतो द्वारा दुर्गनियंत्री दुर्गमापहा दुर्गम ज्ञानंदा दुर्गम दैत्यलोकद्वानला दुर्गमा दुर्गमा लोका दुर्गमात्म स्वरूपिणी दुर्गमार्गप्रदा दुर्गम विद्या दुर्गम ज्ञान संस्थाना दुर्गम ध्यानभासनी दुर्गमोहा दुर्गमगा दुर्गमार्थ स्वरूपिणी दुर्गमा सुरसंतरी दुर्गमायुद्धारणी दुर्गमांगी दुर्गमत्ता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गा भामा दुर्गा बा दुर्गा धारणी। ओम नमः चंडिकाय। ओम श्री दुर्गा अर्पणम नमस्तु। सभी अपने ध्यान अपनी आज्ञा चक्र में दो बहुओं के बीच में माँ कात्यायनी का ध्यान, अपनी चेतना को हम हमारे आज्ञा चक्र में स्थित करेंगे और माँ कात्यायनी का ध्यान करेंगे। बहुत दिव्यता से, बहुत दिव्य ऊर्जा माँ कात्यायनी की सभी में प्रदान हो, यही भाव के साथ दोनों हाथ को क्रॉस करके गोद में रख लेंगे। दोनों लेग क्रॉस, जो भी स्थिति में आप कंफर्ट बैठ सकते हैं उस स्थिति में कमर बिल्कुल सीधी और बहुत गहरे ध्यान में उतरते जाएंगे, जहाँ हम हमारा स्थूल छोड़कर सूक्ष्म से कनेक्ट होते हैं। बहुत ही दिव्य ऊर्जा हमारे भीतर वो प्रवाहित होती है और जो दो नासिका से हम श्वास लेते हैं वही श्वास की एक दौर परम पिता परमात्मा के हाथ में और एक हमारे भीतर प्राण ऊर्जा के रूप में प्रवाहित होती है। उसी श्वास को देखते हुए हमें बहुत गहराई में उतरते जाना है और पूरा चेतना को हमारे आज्ञा चक्र में स्थित करना है। माँ कात्यायनी का ध्यान के लिए बहुत दिव्य ऊर्जा रहती है। ऋषि कात्यायन की पुत्री महाकात्यायनी का छठा स्वरूप का ध्यान करेंगे हम हमारे आज्ञा चक्र, तीसरी नेत्र कहते हैं कई लोग इसे, तो यहाँ ध्यान करेंगे हम बहुत सहज भाव से और गहराई में उतरते जाएंगे। बहुत गहरे और गहरे और गहरे उतरते जाएंगे। बिल्कुल गहराई में शांत भाव से, जैसे घर का दरवाज़ा बंद करते हैं ना, पूरी दीवारें हट गई और पूरे ब्रह्मांड में आप और आप में पूरा ब्रह्मांड समाया हुआ है। यही भाव के साथ महर्षि कात्यायन की पुत्री माँ कात्यायनी का ध्यान करते हुए बहुत दिव्यता से आनंद की अनुभूति करते हुए बहुत सहज भाव से बिल्कुल सीधे, कोई भी दूसरा विचार नहीं आना चाहिए। यही भाव के साथ बहुत दिव्य ऊर्जा हमारे भीतर अनुभव करें। ह्रीं श्रीं कात्यायै स्वाहा, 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 ह्रीं श्रीं कात्यायै स्वाहा। बहुत दिव्य ऊर्जा सभी में प्रवाहित होते हुए सभी के आज्ञा चक्र से पूरे सूक्ष्म देह में प्रवाहित होते हुए ऊर्जा को अनुभव करें। और धीरे धीरे जो भी साधक आगे बैठना चाहते हैं बैठ कर सकते हैं, माँ भगवती की कृपा प्राप्त कर सकते हैं। और जो भी साधक ध्यान करना चाहते हैं कर सकते हैं। आगे हम हमारे स्थूल देह में प्रवेश करेंगे, माँ भगवती की ऊर्जा हमारे स्थूल में अनुभव करेंगे। ह्रीं श्रीं कात्यायने स्वाहा, ह्रीं श्रीं कात्यायने स्वाहा, ह्रीं श्रीं कात्यायने स्वाहा। बहुत दिव्य ऊर्जा हमारे सूक्ष्म से स्थूल में प्रवेश करते हुए अनुभव कर रहे हैं। बहुत आनंद की ऊर्जा अनुभव करें, एक सहज भाव से। बहुत सहज भाव से अनुभव करें। हे माँ, हमारे पूरे स्थूल सूक्ष्म से लेकर स्थूल में आपकी दिव्य ऊर्जा प्रतिदिन प्रवाहित होती रहे, यही भाव के साथ बहुत दिव्य दर्शन, अलौकिक आपका रूप, अलौकिक आपका तेज, हमारे भीतर आपकी ऊर्जा हमारे आज्ञा चक्र के माध्यम से हमारे भीतर प्रवाहित हो, यही दिव्य भाव के साथ बहुत आनंद की अनुभूति करते हुए हम हमारे भीतर ये दिव्य ऊर्जा को अनुभव कर रहे हैं। धीरे धीरे आप अपने स्थूल में प्रवेश कर रहे हैं, बहुत दिव्य आनंद की अनुभूति अनुभव करते हुए अनुभव करें और स्थूल में प्रवेश करते हुए धन्यवाद करें माँ कात्यायनी के दिव्य ऊर्जा का अनुभव करते हुए, आनंद अनुभव करते हुए धीरे धीरे दोनों पाँव को हिलाएंगे, दोनों हाथ की हथेली को रब करके माँ कात्यायनी की दिव्य ऊर्जा अपने भीतर प्रवाहित करते हुए अनुभव करें, बहुत सहज भाव से। हे माँ कात्यायनी, प्रतिदिन हमारे भीतर ये ऊर्जा प्रवाहित रहे और हम बहुत दिव्यता से अपने भीतर वो ऊर्जा को अनुभव कर सके और ऊर्जा हमारे प्रवाहित शरीर में, जिससे हम पूरे समाज में, पूरे घर में सभी के मदद रूप हो सके, यही भाव के साथ दोनों हाथ को आँखों पे स्पर्श करते हुए बहुत धन्यता अनुभव करते हुए अपने अपने गुरु तत्व को और अपने अपने भीतर बैठे शिव शिवा को वंदन करते हुए बहुत धन्यवाद अनुभव करते हुए 5 4 3 2 1 0 करते हुए बहुत ही ऊर्जा अपने भीतर अनुभव करते हुए धन्यवाद। आप सब में बस रहे शिव शिवा गुरु तत्व और सभी में बस रहे शिव शिवा। आज के ध्यान की ध्यान देवी, ज्ञान देवी, घड़ी, आसन, सभी को मेरा कोटि कोटि वंदन। ओम नमः शिवाय। माँ भगवती सबका कल्याण करे, सभी का मंगल हो। ओम नमः शिवाय। जय माँ दुर्गे।